पंचमः विनियोगः। ओम श्री उत्तर चैत्रस्य रुद्र ऋषि महासरस्वती देवता अनुष्टुप छंदः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तर चरित्र पाठे विनियोगः। ध्यानम्। ओम घंटाशूलहलानि शंखमुषले चक्रां धनुसायकं हस्ताब्जैर्दधतीं घनान्तविलस शीतांशुतुल्यप्रभा गौरी देह समुद्भवां त्रिजगतां माधारभूतां पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीं सरस्वती मात की। ओम क्लीं शोभाच पुरा शुंभर शुंभाभ्याम असुराभ्यां सचीपदे त्रैलोक्यं यज्ञभागश्च हृतामदलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनार्धिं च चक्रतुर्वहनिकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः हृताधिकारास्त्रीदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं सर्वमरत्य पराजिताम् तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रतास्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्रै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतामृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मी सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येत्यभिधीयते नमस्तस्यै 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 नमो या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्रे भूतानां चाखिलेषु या भूतेषु तं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णमेतद्व्यापि स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरै पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरेश्वरी शुभानि भद्राण्यभिहन्तु च पदः या साम्प्रतं चोद्धतयेत्यतापिते रस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययोतो ये जनभ्यानुपनन्दन सा प्रवेत्तान् सुरान् सुभ्रोद्भवद्भिस्तु इत्येकः शरीरकोशश्चास्याः समुद्भूता प्रवेशिवा स्तोत्रं ममैते क्रियते सुमदैत्याविनाकृते देवैः समेतैः शुम्भेण पलायिते शरीरकोशाद्यस्याः पार्वत्याश्रिताम्बिका कौशिकेति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूतापि पार्वती कालिकेति समाख्याता हिमाचलकृतास्या ततोऽम्बिका परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भिद्योऽसुं हरिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काव्यास्ते श्रीमहाराज भाषयन्ते हिमाचलम् नैव तादृ क्वचिद्रूपं दृष्टं केनाचिदुत्तमं ज्ञायतं काप्यसौ देवी गृह्यातं चासुरेश्वर स्त्रीरत्नमती चारुभङ्गी द्योतयन्ती दिशस्त्विषा साधु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजास्वादीनि वै प्रभो
त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोचै स्रवाहयः विमानं हंससंयुक्तामेततिशतैतेङ्गणे रत्नभूतमिहानीतं यदासीद्वेदसेद्भुतं निधिरेष महापरमः समानीतो धनेश्वरात् किञ्जिल्किनीं ददौषाभिर्मालामालान् पङ्कजां छत्रं त्रैवारुणं गेहे काञ्चनस्त्रामि तिष्ठति तथायं स्यन्दनवरो यः पुरासेत् प्रजापतेः मृत्योतकान्तिदा नाम शक्तिरेष त्वया हृता पासा सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याद्विजातश्च समस्तारत्नजातयः वाहने दौभ्यम् अग्निशौचे शवाससे एवं दैत्रेन्द्ररत्नानि समस्तान्यहतानि च श्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सागरमुण्डयो प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाप्येति सम्प्रेत्य तथा कार्यं त्वया लघु सा तत्र गत्वा यत्रासे शैलोदेशेति सोहने सा देवी तां तथा प्राह संलक्षणं मधुराया गिरा दूतोवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये वरहेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यानि यताः शुश्रुतत मम त्रैलोक्यमखिलं मम देवावसानुगवः यज्ञभागानहं सर्वानुपास्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वस्यान्न शेषतः तथैव रत्नं च हत्वा देवेन्द्रवाहनम् क्षीरोदमतनोद्भूतमस्वरत्नं ममामरेः उच्चैः श्रवणसंज्ञं तं प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्यैव सोहने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयम् सामसमानुपागच्छ यतो रत्नभुजो वयम् मां माममानुजं वापे निशुम्भामुरविक्रमम् भजत्वं चञ्चलापाङ्गे रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रायेतं धार्यते जगत् देव्योवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपते शुम्भो निशुम्भश्चापि तादृशः किं त्वत्रयपतिज्ञातं मिथ्या तत्क्रियते कथम् श्रूयतामल्लबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भरता भविष्यति तदा गच्छ शुम्भोत निशुम्भो वा महासुरः मां जित्वा किंचिदेवान पाणिं गृह्णातु मे लघु दूतोवाच अवलिप्तासि मय्यं तं देवि लोहि ममागतः त्रैलोक्ये तिष्ठे दग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वैयुधे तिष्ठन्ति सम्मुखे देवी किं पुनः श्रेतुमेकिका इन्द्राद्या सकला देवास्तस्तु येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीं प्रयासति सन्मुखम् सा तुं गच्छ मयैवोक्ता पार्श्वशुम्भनिशुम्भयोः केशाकर्षणनिर्धूत गौरवामागमिष्यसे देव्योवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवेयवान् किं करोमि प्रतिज्ञा मे यदमालोचिता पुरा
सात्वं गच्छमयोक्तं ते यदि तत्सर्वमादतः तदा चक्षुषुरेन्द्राय सदयं तनोतु तत्। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मनमंतरे देवी महात्म्ये अम्बा अर्पणमस्तु सत्याः सन्तु जयमानस्य कामाः।